नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ध्याने योगमिति षष्ठतम अध्यायात् समुद्धृतः दशमः श्लोकः अहमत्र पठामि। योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यदचित्तात्मा निराशीरपरिग्रहः। अथ श्लोकस्य पदच्छेदः। योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यदचित्तात्मा निराशी अपरिग्रहः। अथ अन्वयः। योगी रहसि एकाकी स्थितः यदचित्तात्मा निराशी अपरिग्रहः सततम् आत्मानं युञ्जीत। अन्ते श्लोकस्य सारांशश्च। योगस्थः सर्वदा विजनस्थले एकाकी भूत्वा उपविष्टः सन् स्वान्तःकरणम् इन्द्रियादीन् च नियन्त्र्य स्वकामान् उपेक्ष्य मनोदेहान् विनियन्त्र्य च चित्तवृत्तीन् निरोधयेत् इति श्लोकस्य सारांशः। धन्यवादः।